चरकसंहिता सूत्रस्थानं चतुर्थोऽध्यायः षड्विरेचनशताश्रितीयोऽध्यायः अथातः षड्विरेचनशताश्रितीयमध्यायं व्याख्यास्यामः इति हस्माह भगवान् आत्रेयः। इह खलु षड्विरेचनशतानि भवन्ति। षड्विरेचनाश्रयाः पञ्चकषाययोनयः पञ्चविधं कषायकल्पनं पञ्चाशन्महाकषायाः पञ्चकषायशतानि इति संग्रहः। षड्विरेचनशतानि इति यदुक्तं तदिह संग्रहेण उदाहृत्य विस्तरेण कल्पोपनिषदि व्याख्यास्यामः। तत्र त्रयस्त्रिंशद्योगशतं प्रणीतं फलेषु 39 जीमूतकेषु योगाः 45 इक्ष्वाकुषु धामार्गवः षष्टिधा भवति योगयुक्तः कुटजस्तु 18 योगमेति कृतवेधनं षष्टिधा भवति योगयुक्तं श्यामात्रिवृद्योगशतं प्रणीतं दशापरे चात्र भवन्ति योगाः चतुरङ्गुलो 12 योगमेति लोध्रं विधौ 16 योगयुक्तं महावृक्षो भवति 20 योगयुक्तः 39 सप्तलाशङ्खिन्योर्योगाः 48 दन्तीद्रवन्त्योः इति षड्विरेचनशतानि। षड्विरेचनाश्रया इति क्षीरमूलत्वक्पत्रपुष्पफलानीति। पञ्चकषाययोनय इति मधुरकषायोम्लकषायः कटुकषायस्तिक्तकषायः कषायकषायश्चेति तन्त्रे संज्ञा। पञ्चविधं कषायकल्पनमिति तद्यथा स्वरसः कल्कः श्रुतः शीतः फाण्टः कषाय इति। यन्त्रनिष्पीडिताद् द्रव्याद्रसः स्वरस उच्यते। यः पिण्डो रसपिष्टानां स कल्कः परिकीर्तितः। वह्नौ तु क्वथितं द्रव्यं श्रुतमाहुश्चिकित्सकाः। द्रव्यादापोत्थितात्तोये प्रतप्ते निशि संस्थितात् कषायो योऽभिनिर्याति स शीतः समुदाहृतः। क्षिप्त्वोष्णतोये मृदितं तत्फाण्टं परिकीर्तितं तेषां यथापूर्वं बलाधिक्यम्। अतः कषायकल्पना व्याध्यातुरबलापेक्षिणी न तु एवं खलु सर्वाणि सर्वत्रोपयोगीनि भवन्ति। पञ्चाशन्महाकषाया इति यदुक्तं तदनुव्याख्यास्यामः। तद्यथा जीवनीयो ब्रूहणीयो लेखनीयो भेदनीयः सन्धानीयो दीपनीय इति षट्कः कषायवर्गः। बल्यो वर्ण्यः कण्ठ्यो हृद्य इति चतुष्कः कषायवर्गः। तृप्तिघ्नोर्षोघ्नः कुष्ठघ्नः कण्डूघ्नः कृमिघ्नो विषघ्न इति षट्कः कषायवर्गः। स्तन्यजननः स्तन्यशोधनः शुक्रजननः शुक्रशोधन इति चतुष्कः कषायवर्गः। स्नेहोपगः स्वेदोपगो वमनोपगो विरेचनोपग आस्थापनोपगोऽनुवासनोपगः शिरोविरेचनोपग इति सप्तकः कषायवर्गः। छर्दिनिग्रहणस्तृष्णानिग्रहणो हिक्कानिग्रहण इति त्रिकः कषायवर्गः। पुरीषसंग्रहणीयः पुरीषविरजनीयो मूत्रसंग्रहणीयो मूत्रविरजनीयो मूत्रविरेचनीय इति पञ्चकः कषायवर्गः। कासहरः श्वासहरः शोथहरो ज्वरहरः श्रमहर इति पञ्चकः कषायवर्गः। दाहप्रशमनः शीतप्रशमनः उदर्दप्रशमनः अङ्गमर्दप्रशमनः शूलप्रशमनः इति पञ्चकः कषायवर्गः। शोणितस्थापनो वेदनास्थापनः संज्ञास्थापनः प्रजास्थापनो वयस्थापन इति पञ्चकः कषायवर्गः। इति पञ्चाशन्महाकषाया महतानि च कषायाणां लक्षणोदाहरणार्थं व्याख्याता भवन्ति। तेषामेकैकस्मिन् महाकषाये 10 अवयविकान् कषायान् अनुव्याख्यास्यामः। तान्येव पञ्चकषायशतानि भवन्ति। तद्यथा जीवकर्षभकौ मेदा महामेदा काकोली
क्षीरकाकोली मुद्गपर्णी माषपर्ण्यौ जीवन्ति मधुकमिति दशेमानि जीवनीयानि भवन्ति। क्षीरिणी राजक्षवक अश्वगंधा काकोली क्षीरकाकोली वाट्यायनी भद्रौदनी भारद्वाजी पयस्यर्षगंधा इति दशेमानि ब्रूहणीयानि भवन्ति। मुस्तकुष्ठहरिद्रा दारुहरिद्रा वचातिविषा कटुरोहिणी चित्रकचिरबिल्वहैमवत्य इति दशेमानि लेखनीयानि भवन्ति। सुवहा अर्कोरुबुक अग्निमुखी चित्रा चित्रक चिरबिल्वशङ्खिनी शकुलादनी स्वर्णक्षीरिण्य इति दशेमानि भेदनीयानि भवन्ति। मधुकमधुपर्णी पृश्निपर्णी अम्बष्ठकी समङ्गा मोचरसधातकी लोध्रप्रियङ्गुकट्फलानीति दशेमानि सन्धानीयानि भवन्ति। पिप्पली पिप्पलीमूल चौव्यचित्रक शृङ्गवेर अम्लवेतसमरिचाजमोदा भल्लातकास्थिहिङ्गुनिर्यासा इति दशेमानि दीपनीयानि भवन्ति। इति षट्कः कषायवर्गः। ऐन्द्री ऋषभि अतिरसा ऋष्यप्रोक्ता पयस्या अश्वगंधा स्थिरारोहिणी बला अतिबला इति दशेमानि बल्यानि भवन्ति। चन्दनतुङ्ग पद्मकोशीर मधुकमैजिष्ठा सारिवा पयस्यासिता लता इति दशेमानि वर्ण्यानि भवन्ति। सारिवेक्षुमूल मधुकपिप्पली द्राक्षा विदारी कैटर्यहंसपादी बृहती कण्टकारिका इति दशेमानि कण्ठ्यानि भवन्ति। आम्र आम्रातक लिकुच करमर्द वृक्षाम्ल अम्लवेतस कुवलबदर दाडिम मातुलुङ्गानीति दशेमानि हृद्यानि भवन्ति। इति चतुष्कः कषायवर्गः। नागरचौव्यचित्रकविडङ्गमूर्वा गुडूचि वचा मुस्तपिप्पली पटोलानीति दशेमानि तृप्तिघ्नानि भवन्ति। कुटज बिल्व चित्रक नागरातिविषा अभया धन्वयासक दारुहरिद्रा वचा चौव्यानीति दशेमानि अर्शोघ्नानि भवन्ति। खदिराभयामलक हरिद्रारुष्कर सप्तपर्णारग्वध करवीर विडङ्ग जातिप्रवाला इति दशेमानि कुष्ठघ्नानि भवन्ति। चन्दन नलद कृतमाल नक्तमाल निम्बकुटज सर्षप मधुक दारुहरिद्रा मुस्तानीति दशेमानि कण्डूघ्नानि भवन्ति। अक्षीव मरिच गण्डीर केबुक विडङ्ग निर्गुण्डी किणिः श्वदंष्ट्रा वृषपर्णिकाखुपर्णिका इति दशेमानि कृमिघ्नानि भवन्ति। हरिद्रामैजिष्ठा सुवहा सूक्ष्मैला पालिन्दी चन्दनकतक शिरीष सिन्धुवार श्लेष्मातका इति दशेमानि विषघ्नानि भवन्ति। इति षट्कः कषायवर्गः। वीरणशालिषष्टिकेक्षुवालिका दर्भकुशकाशगुन्द्रेत्कटकतृणमूलानीति दशेमानि स्तन्यजननानि भवन्ति। पाठामहौषधसुरदारु मुस्तमूर्वा गुडूची वत्सकफलकिराततिक्तक कटुरोहिणी सारिवा इति दशेमानि स्तन्यशोधनानि भवन्ति। जीवकर्षभक काकोली क्षीरकाकोली मुद्गपर्णी माषपर्णी मेदा वृद्धरुहा जटिला कुलिङ्गा इति दशेमानि शुक्रजननानि भवन्ति। कुष्ठ एलवालुक कट्फल समुद्रफेन कदम्बनिर्यासेक्षु काण्डेक्षु इक्षुरक वसुक उशीराणीति दशेमानि शुक्रशोधनानि भवन्ति। इति चतुष्कः कषायवर्गः। मृद्विका मधुक मधुपर्णी मेदा विदारी काकोली क्षीरकाकोली जीवक जीवन्ती शालपर्ण्य इति दशेमानि स्नेहोपगानि भवन्ति। शोभाञ्जनकैरण्डार्क वृश्चिर पुनर्नवा यवतिलकुलत्थमाशवदराणीति दशेमानि स्वेदोपगानि भवन्ति। मधुमधुक कोविदार कर्बुदार नीपविदुलबिम्बी क्षणपुष्पी सदापुष्पा प्रत्यक्पुष्पा इति दशेमानि वमनोपगानि भवन्ति। द्राक्षा काश्मर्य परूषकाभयामलक बिभीतक कुवलबदर कर्कन्धु पीलूनीति दशेमानि विरेचनोपगानि भवन्ति। त्रिवृद्बिल्व पिप्पली कुष्ठसर्षप वचा वत्सकफल शतपुष्पा
मधुकमदनफलानीति दशेमानि आस्थापनोपगानि भवन्ति। रास्नासुरदारुबिल्वमदनशतपुष्पा वृष्टिरपुनर्नवाश्वदंश्राग्निमन्थश्योनाका इति दशेमानि अनुवासनोपगानि भवन्ति। ज्योतिष्मती क्षवकमरीचपिप्पली विडङ्ग शीघ्रसर्षपापामार्गतण्डुल श्वेता महाश्वेता इति दशेमानि शिरोविरेचनोपगानि भवन्ति। इति सप्तकः कषायवर्गः। जम्बु आम्रपल्लव मातुलुङ्गाम्लबदर दाडिमयवयष्टिकोशीर मृल्लाजा इति दशेमानि छर्दिनिग्रहणानि भवन्ति। नागरधन्वयवासक मुस्तपर्पटक चन्दनकिराततिक्तक गुडूची ह्रीवेरधान्यकपटोलानीति दशेमानि तृष्णानिग्रहणानि भवन्ति। षटीपुष्करमूलबदरबीजकण्टकारिका बृहती वृक्षरुहा अभया पिप्पली दुरालभा कुलीरशृङ्ग्य इति दशेमानि हिक्कानिग्रहणानि भवन्ति। इति त्रिकः कषायवर्गः। प्रियङ्गु अनन्ता आम्रास्थि कट्वङ्ग लोध्र मोचरस समङ्गा धातकीपुष्प पद्मा पद्मकेशराणीति दशेमानि पुरीषसङ्ग्रहणीयानि भवन्ति। जम्बुशल्लकी त्वक्कच्छुरा मधुकशाल्मली श्रीवेष्टकभृष्टमृत्पयस्योत्पलतिलकणा इति दशेमानि पुरीषविरजनीयानि भवन्ति। जम्बु आम्रप्लक्षवटकपीतनोडुम्बराश्वत्थ भल्लातकाश्मन्तकसोमवल्का इति दशेमानि मूत्रसङ्ग्रहणीयानि भवन्ति। पद्मोत्पलनलिनकुमुदसौगन्धिकपुण्डरीकशतपत्र मधुकप्रियङ्गुधातकीपुष्पाणीति दशेमानि मूत्रविरजनीयानि भवन्ति। वृक्षादनीष्वदंष्ट्रावसुकवशिरपाषाणभेद दर्भकुशकाशगुन्द्रेत्कटमूलानीति दशेमानि मूत्रविरेचनीयानि भवन्ति। इति पञ्चकः कषायवर्गः। द्राक्षा अभया आमलक पिप्पली दुरालभा शृङ्गी कण्टकारिका वृश्चिरपुनर्नवा तामलक्य इति दशेमानि कासहराणि भवन्ति। षटीपुष्करमूल अम्लवेतस एला हिङ्गु अगुरु सुरसा तामलकी जीवन्ती चण्डा इति दशेमानि श्वासहराणि भवन्ति। पाटलाग्निमन्थश्योनाकबिल्व काश्मरीयकण्टकारिका बृहती शालपर्णी पृष्टिपर्णी गोक्षुरका इति दशेमानि श्वयथुहराणि भवन्ति। सारिवा शर्करा पाठा मैजिष्ठा द्राक्षा पीलुपरूषकाभयामलकबिभीतकानीति दशेमानि ज्वरहराणि भवन्ति। द्राक्षा खर्जूर प्रियाल बदर दाडिम फल्गु परूषकेक्षु यवषष्टिका इति दशेमानि श्रमहराणि भवन्ति। इति पञ्चकः कषायवर्गः। लाजा चन्दन काश्मरीयफल मधुक शर्करा नीलोत्पल उशीर सारिवा गुडूची ह्रीबेराणीति दशेमानि दाहप्रशमनानि भवन्ति। तगरागुरु धान्यक शृङ्गवेर भूतिकवचा कण्टकारी अग्निमन्थश्योनाक पिप्पल्य इति दशेमानि शीतप्रशमनानि भवन्ति। तिन्दुकप्रियाल बदर खदिर कदर सप्तपर्ण अश्वकर्ण अर्जुन असन अरिमेदा इति दशेमानि उदर्दप्रशमनानि भवन्ति। विदारिगन्धा पृश्निपर्णी बृहती कण्टकारिका एरण्डकाकोली चन्दनोशीरैला मधुकानीति दशेमानि अङ्गमर्दप्रशमनानि भवन्ति। पिप्पलीमूलचौव्यचित्रक शृङ्गवेर मरीच अजमोदा अजगन्धा अजाजी गण्डीराणीति दशेमानि शूलप्रशमनानि भवन्ति। इति पञ्चकः कषायवर्गः। मधुमधुक रुधिरमोचरस मृत्कपाल लोध्र गैरिक प्रियङ्गुशर्करा लाजा इति दशेमानि शोणितस्थापनानि भवन्ति। शालकट्फल कदम्ब पद्मक
तुम्ब मोचरस शिरीष वैञ्जुलैलवालुकाशोका इति दशेमानि वेदनास्थापनानि भवन्ति। हिङ्गुकैटर्य अरिमेदा वचा चोरक वयस्था गोलोमी जटिला पलङ्कषाशोकरोहिण्य इति दशेमानि संज्ञास्थापनानि भवन्ति। ऐन्द्री ब्राह्मी शतवीर्या सहस्रवीर्या अमोघा अव्यथा शिवारिष्टा वाट्यपुष्पी विश्वक्सेनकान्ता इति दशेमानि प्रजास्थापनानि भवन्ति। अमृता अभया धात्री मुक्ता श्वेता जीवन्त्यतिरसा मण्डूकपर्णी स्थिरा पुनर्नवा इति दशेमानि वयःस्थापनानि भवन्ति। इति पञ्चकः कषायवर्गः। इति पञ्चकषायशतानि अभिसमस्य पञ्चाशन्महाकषाया महताञ्च कषायाणां लक्षणोदाहरणार्थं व्याख्याता भवन्ति। न हि विस्तरस्य प्रमाणमस्ति न चाप्यतिसंक्षेपोऽल्पबुद्धीनां सामर्थ्यायोपकल्पते। तस्मादनतिसंक्षेपेणानतिविस्तरेण चोपदिष्टाः। एतावन्तो हि अलमल्पबुद्धीनां व्यवहाराय बुद्धिमताञ्च स्वालक्षण्य अनुमानयुक्तिकुशलानामनुक्तार्थज्ञानाय इति। एवं वादिनं भगवन्तमात्रेयमग्निवेश उवाच नैतानि भगवन् पञ्चकषायशतानि पूर्यन्ते तानि तानि हि एव अङ्गानि उपप्लवन्ते तेषु तेषु महाकषायेषु इति। तमुवाच भगवानात्रेयः नैतदेवं बुद्धिमता द्रष्टव्यमग्निवेश। एकोऽपि हि अनेकां संज्ञां लभते कार्यान्तराणि कुर्वन् तद्यथा पुरुषो बहूनां कर्मणां करणे समर्थो भवति स यद्यत् कर्म करोति तस्य तस्य कर्मणः कर्तृकरणकार्यसम्प्रयुक्तं तत्तद्गौणं नामविशेषं प्राप्नोति। तद्वदौषधद्रव्यमपि द्रष्टव्यम्। यदि च एकमेव किञ्चिद्द्रव्यमासादयामस्तथा गुणयुक्तं यत् सर्वकर्मणां करणे समर्थं स्यात् कस्ततोऽन्यदिच्छेदुपधारयितुमुपदेष्टुं वा शिष्येभ्य इति। तत्र श्लोकाः यतो यावन्ति यैर्द्रव्यैर्विरेचनशतानि षट् उक्तानि सङ्ग्रहेणेह तथैवैषां षडाश्रयाः। रसालवणवर्ज्याश्च कषाय इति संज्ञिताः। तस्मात् पञ्चविधा योनिः कषायाणामुदाहृता। तथा कल्पनमप्येषामुक्तं पञ्चविधं पुनः महताञ्च कषायाणां पञ्चाशत् परिकीर्तिता। पञ्च चापि कषायाणां शतान्युक्तानि भागशः। लक्षणार्थं प्रमाणं हि विस्तरस्य न विद्यते। न चालमतिसंक्षेपः सामर्थ्यायोपकल्पते अल्पबुद्धेरयं तस्मान्नातिसंक्षेपविस्तरः। मन्दानां व्यवहाराय बुधानां बुद्धिवृद्धये पञ्चाशत्को ह्ययं वर्गः कषायाणामुदाहृतः। तेषां कर्मसु बाह्येषु योगमाभ्यन्तरेषु च संयोगञ्च प्रयोगञ्च यो वेद स भिषग्वरः। इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने षड्विरेचनशताश्रितीयो नाम चतुर्थोऽध्यायः। इति भेषजचतुष्कः।